नमः सिद्धिस्वरूपायै वरदायै नमो नमः। नमः कश्यपकन्यायै शङ्करायै नमो नमः। बालानां रक्षणकर्त्रै नागदेव्यै नमो नमः। नमः आस्तिकमात्रे ते जरत्कार्वै नमो नमः। तपस्विन्यै च योगिन्यै नागस्वस्रे नमो नमः। साध्वै तपस्यारूपायै शम्भुशिष्ये च ते नमः। इति ते कथितं लक्ष्मी मनसायास्तवं महत्। यः पठति नित्यमिदं श्रावयेद्वापि भक्तितः। तस्य सर्पभीतिर्वै विशोऽप्यमृतं भवति। वंशाज।